मालादुषोर्मधुकरेव महोद्बले याम श्यामे श्रियं धृतसागरसम्भवाजाः नम विश्वामरेमदादक्षम् आनन्दहिरदकं रविद्विषोऽपे मे ईशन्निषेधमये क्षणमिक्षणार्धम् इन्देवरोदररहोदरमिन्दिरायाः नम आमीलिताक्षमधिगम्यमुदामुकुन्दम् मानन्दगन्धमनिमेषमनङ्गतन्त्रम् आगेकरस्थितकरणेकभक्ष्मनेत्रम् भूच्चेपवेन्मोभुजङ्गसयाङ्गनायाः कालाम्बुदारदोरसगैटभारेः धाराधरे स्फुरदियातिसङ्गने वाम मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे श्रुतभार्गवनन्दनायाः भावान्तरे मृतकौस्तवेयाः हाराहरे वहरणीरमये विपादे मे कामप्रदा भगवतोऽपि कटाक्षमालाः कल्याणमामहतु मे कमलालयायाः प्राप्तं पदं प्रथमतः खलु यद्प्रभावादो माङ्गल्यपाजमदमादिनि मन्मते नाम मय्यावदेत्तः देहमन्दरमीक्षणार्धम् मन्दालसञ्चमकरालय कन्यकायाः दज्जादयानुपनो द्रविणाम्बुतारामम् अस्मिन्नकञ्चन विषङ्गशोभिषण्णे दुष्कर्म भवनीय चिराय दूरम् नारायण प्रणमयेनेनाम्बवाहम इष्टा विशिष्टमतयोपयादयात दुष्टाः दुष्टिः प्रविष्टपदं सुलभं भजन्ते मे दुष्टिः प्रविष्टकमलोदर दीप्तिरिष्टामो पुष्टिं गृढेष्टमो पुष्करविष्टरायाः कीर्ते वरेति गरुडद्वय सुन्धरेते मे शाकम्भरेति शेषेकरवल्लभेते मे सृष्टिस्थिते प्रलयगे समुचिताये मे तस्मै नमस्त्रिभुवने गुरोस्तरण्ये मे सृच्छे नमोति शुभकर्मफलप्रशोच्ये मे रच्चे नमोति रमणीय गुणान्नवाजे मे केतनाजे मे नमोति पुरुषोत्तमवल्लभाये मे नमोति नाळीकनिभाजनाजे मे नमो सिद्धो जन्मभूम्ये मे नमोति सोमामृतसोदराये मे नमोति नारायणवल्लभाये मे नमोति हेमाम्बुजपीठिकाये मे नमोस्तु भूमण्डलनायिकाये मे नमोति देवादयापराये मे नमोति साङ्गायुधवल्लभाय मे नमोति देव्ये दुर्गनन्दनाय मे नमोति विष्णोरर्धस्थिताय मे नमोति लक्ष्मे कमलालयाय मे नमोति दामोदरवल्लभाय मे नमोति कन्ये कमलेक्षणाय मे नमोति भोच्चे भुवनप्रशोच्ये मे नमोति देवादिभिरच्युताय मे नमोति नन्दात्मजवल्लभाय मे संपत्करा सकलेन्द्रिय नंदनानि मे साम्राजनायुता हरोरुहाक्षि मे तद्वन्दना हृदा हरिणोज्जतानि मे मामेव मातृसङ्गलयन्तु मान्ये मे श्रीकटाक्षसमुपासना विधिः मे सकलाद सम्पदः